व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेत विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य पूर्वोऽभ्यासः उभे अभ्यस्तम् इति सूत्रद्वये व्याख्यानं जायमानं वर्तते। पूर्वोऽभ्यास इति सूत्र विषये काशिकाकारः वदति अत्र एकाचे द्वे प्रथमस्य इति सूत्रात् द्वे इत्यस्य अनुवृत्तिरत्र भवति। तदर्थात् इह द्वे इति प्रथमान्तं पदं षष्ठ्यन्तं जायते। यतो हि उपस्थितत्वात् अस्मिन् प्रकरणे ये द्वे विहिते अर्थात् यत्र द्वित्वविधानं वर्तते तयोः द्वित्वसम्प्राप्तयोः यः पूर्वः अवयवः तस्य अभ्यास इति संज्ञा भवति। यथा पच इति धातुः अत्र लिटि सति लिट् धातोरनभ्यासस्य इति सूत्रेण पच इत्यस्य द्वित्वे सति पच पच अ इति भवति। यदा हि लिटः स्थाने तत्र प्रथम पुरुषैकवचनं तिप्रत्यये सति अत्र एव रूपं जायते। तिपः तत्र अडल् इति आदेशः तत्र अडल् इत्यत्रापि केवलम् अ एव अवशिष्यते इति कृत्वा पच अ इत्यवस्थायां द्वित्वे सति पच पच आ इति अवस्था भवति। तदा एतत् सूत्रं प्रवर्तते। अत्र द्वित्वविधानं वर्तते पचित्यत्र पच पचि इति स्वरूपं वर्तते द्वित्वे सति। तत्र प्रथमः अवयवः प्रथमः पच तस्य अभ्यास संज्ञा भवति अनेन सूत्रेण। तेन पच पच अ इत्यत्र प्रथमः पच अभ्यास संज्ञकः भवति। अनन्तरं तत्र हलादिशेषादिकार्ये कृते सति अन्येषु कार्येषु सत्सु पपाचिति रूपं जायते। एवं तस्मादेव पच धातुः यदा सन प्रत्ययः तदा पच स इति भवति। असंज्ञो हि द्वित्वे सति पच पच स इति भवति। तत्रापि प्रथमः यः पच तस्य पूर्वाभ्यास इत्यनेन अभ्यास संज्ञा जायते। अनन्तरं तत्र अभ्यास संबंधी कार्ये कृते सति विपक्ष इत्यवस्थायां धातुत्वे सति लडादिकार्ये सति विपक्षति इति रूपं जायते। एवं पच धातु यदा यङ् प्रत्ययः तदा पापच्यते इति रूपं जायते। सर्वत्रापि एवमेव भवति। हू धातुः वर्तते। हू दलयोः तत्र लटि टीपि सति शपि कृते
ज्योत्यत्यभिश्लुति उश्लु विधान उश्लु इति पदेन शपः लुकि तत्र श्लौ इति सूत्रेण द्वित्वे सति हुः जुहु जुहोति इति उक्तं भवति। एवं पच धातोरेव अण्यन्त पच धातु यदा लुङ् लकारः तदा चङि सति अपि पचति इति रूपं भवति। तो एवं यत्र द्वित्वम् अनन्तरम् अभ्याससंज्ञा तानि कानिचित् उदाहरणानि अत्र काशिकाकारेण दर्शितानि सन्ति। एवमेव अभ्याससंज्ञायाः अपरमपि प्रयोजनम्। एकं प्रयोजनं तु भवति अभ्याससंज्ञायाः हलादिशेषादिकार्यम्, अनन्तरं द्वित्वादि तत्र तत्र इत्वादिकार्यं दीर्घादिकार्यं भवति। अत्र अग्रे वर्तते अत्र लोपोऽभ्यासस्य इत्येवं रूपेण इत्येवं भूतानि अपि सूत्राणि सन्ति यानि अभ्याससंज्ञकस्य उदाहरणत्वेन स्वीकृतानि सन्ति। अग्रे तावत् एतस्मिन् विषये भाष्यग्रन्थे कीदृशः विचारः तस्मिन् विषये वयं पश्यामः। भाष्यकारः प्रथममे प्रश्नं विदधाति पूर्वोऽभ्यासः इत्युच्यते कस्य पूर्वः अभ्याससंज्ञः भवति। भवान् पूर्वोऽभ्यासः इति सूत्रं वदति, कस्य पूर्वः भागः अभ्याससंज्ञः भवति इति एतद्विषये किञ्चित् प्रतिपादितं वर्तते। उच्यते यत्र द्वे इति वर्तते, अत्र द्वे इति वर्तते। अत्र द्वे अर्थात् यथा पूर्वम् अस्माभिः उक्तमासीत् यत् एकाचे द्वे प्रथमस्य इत्यत्र अधिक इति अधिकारसूत्रं तस्मात् सूत्रात् तत्र द्वे इत्यनुवर्तते। तस्य षष्ठ्यन्तेन विपरिणामः। तेन यत्र द्वे द्वयोः तत्र यत् द्वित्वं वर्तते तत्र प्रथमः यः भागः अवयवः तत्र एतत् सूत्रं प्रवर्तते अर्थात् तस्य अभ्याससंज्ञां विदधाति। प्रश्नः भवति स तर्हि तथा निर्देशः करणीयः। उच्यते न करणीयः न कर्तव्यः अर्थात् विभक्ति परिणामो भविष्यति। यद्यपि द्वे इति प्रथमान्तं पदम् अत्र द्वे इति षष्ठ्यन्तं पदम् अभिलषितं वर्तते तर्हि द्वयोः इति वक्तव्यम्, किन्तु तथा निर्देशः न करणीयः। कथं न करणीयः? अर्थात् विभक्ति विपरिणाम भविष्यति। यदा तस्य सूत्रस्य अर्थः भवति तथैव ते तद् सूत्रघटकानाम् अनुवृत्तानां वा पदानां तेनैव रूपेण तेषां विभक्ति विपरिणामः भवति इति नियमः वर्तते। अतः अत्र निर्देशस्य आवश्यकता नास्ति, अर्थात् एव विभक्ति परिणामः स्वयमेव भविष्यति। कथं भविष्यति विभक्ति परिणामः? तथा उच्यते उदाहरणत्वेन उच्चानि देवदत्तस्य गृहाणि इति अत्र एकं वाक्यं वर्तते। आमन्त्रयस्व एनम्। उच्चानि देवदत्तस्य गृहाणि आमन्त्रयस्व एनम् इति विद्यते। अत्र एनम् इति द्वितीयान्तं पदमपेक्षितं, देवदत्तस्य इति षष्ठ्यन्तं पदं वर्तते। देवदत्तस्य गृहाणि एवं रूपेण तत्र वर्तते। तो कथम् एतत् पदं द्वितीयान्तं भविष्यति? यस्य पदस्य सम्बन्धः करणीयः तत् पदं द्वितीयान्तम् अपेक्षितमस्ति। अतः तत्रापि विभक्ति विपरिणामः भवति। अर्थात् अतएव अत्र उच्यते देवदत्तम् इति गम्यते। एवमेव देवदस्य गावः अश्वा हिरण्यम् इति वाक्यं वर्तते। देवदत्तस्य गावः, देवदत्तस्य अश्वाः, देवदत्तस्य हिरण्यम्। आढ्यो वैधवेयः
अनन्तरम् आढ्यो वैभवेयः। तो कः आढ्यो वैभवेयः भवति? उच्यते यस्य प्रसंगः। कस्य प्रसंगः? देवदत्तस्य। अतः देवदत्त इति गम्यते, देवदत्तस्य ज्ञानं भवति। अत्रापि देवदत्तस्य गावो अश्वा हिरण्यम् इति वाक्ये देवदत्तस्य इत्येवं षष्ठ्यन्तं पदम् उपात्तं वर्तते। अनन्तरं यत् पदद्वयम् आढ्यो वैभवेयः एवं रूपेण यद् विशेषण इति पदद्वयं वर्तते, तत्र विशेषस्यापि प्रथमान्तत्वेन अपेक्षा वर्तते, किन्तु वाक्यघटकं पदं षष्ठ्यन्तं वर्तते। तो कथं प्रथमान्तत्वेन ज्ञानं स्यात् इति प्रश्नः उदेति। तत्रापि उच्यते तथैव। अतएव अत्र देवदत्तस्य गावो अश्वा हिरण्यम् आढ्यो वैभवेयः देवदत्त इति गम्यते। पुरस्तात् षष्ठी निर्दिष्टं सदर्थात् प्रथमानिष्टं द्वितीयानिष्टं च भवति। अर्थात पूर्वं यत् षष्ठ्यन्तत्वेन उपदिष्टं वर्तते पदं, तदेव पदं सदर्थात् अर्थात अभिलषितस्य अर्थस्य अपेक्षणात् प्रथमा निर्दिष्टं द्वितीया निर्दिष्टं च भवति तत् उभयं भवति। ता देवदत्तस्य गावो हिरण्यम् आढ्यो वैभवेयः अत्र प्रथमा इत्यस्य परिचयः प्राप्तः। एवं अत्र तथा निर्दिष्टं वर्तते। एवं यहापि पुरस्तात् प्रथमानिष्टं सदर्थात् षष्ठी निर्दिष्टं भविष्यति। अतः न कश्चन दोषः अत्र एवं वक्तव्यं भवति। इत्थम् एतस्मिन् सूत्रे भगवता भाष्यकारेण प्रतिपादितम्। अग्रे तावत् सूत्रं वर्तते उभे अभ्यस्तम्। उभे अभ्यस्तम् इति सूत्रविषये काशिकाकारः वदति द्वे इति वर्तमाने उभे ग्रहणं समुदाय संज्ञा प्रतिपत्त्यर्थम्। उभे इति शब्दः नित्य द्विवचनान्तः। अतः उभे इति पदेन द्विवचनस्य ग्रहणं भवति। एवमेव द्वीति शब्दादपि द्वित्वस्य ग्रहणं बोधनं भवति। अत्र एकाचे द्वे प्रथमस्य इति सूत्रात् द्वे इति प्रकरणतः प्राप्तं वर्तते। पुनः अत्र उभे इति पदं कथम् अत्र सूत्रकारेण उपदिष्टम् इति प्रश्नः भवति। तस्मिन् विषये ग्रन्थकारः कथयति द्वे इति वर्तमाने उभे ग्रहणं समुदाय संज्ञा प्रतिपत्त्यर्थम्। अर्थात यत्र द्वित्वं वर्तते तत्र द्वित्व विशिष्टस्य तस्य शब्दस्य रूपद्वयस्य संपूर्णस्य ग्रहणं यथा स्यात् एतदर्थम् उभे इत्युक्तं वर्तते। उभे ग्रहणं समुदाय संज्ञा प्रत्यर्थतः यत्र यस्य द्वित्वं विहितं तय द्वित्व विशिष्टयोः तयोः समान रूपकयोः पदयोः अभ्यस्त संज्ञायार्थं ग्रहणं भवति। तेन उभे अभ्यस्तम् इति सूत्रेण तयोः द्वयोः द्वित्वविशिष्टयोः शब्दयोः ग्रहणं भवति अभ्यास संज्ञार्थम्। अतः अनयोः द्वयोः तत्र अभ्यस्त संज्ञा भवति। कथं वर्तते? समुदाय संज्ञा वृत्ति प्रत्यर्थम्। समुदाय संज्ञायाः ज्ञानं यथा स्यात् तदर्थम् अत्र वर्तते। अतएव तस्य सूत्रस्य अर्थं वदति काशिकाकारः। ये द्वे विहिते ते उभे अपि समुदिते अभ्यस्त संज्ञे भवतः। अर्थात द्वित्व विशिष्टस्य सर्वस्य तस्य समुदायस्य अभ्यस्त संज्ञा भवति। समुदिते अति उक्तम्। न तु पूर्वस्य न तु परस्य, अभी तो उभयोः
अभस्ते इति संज्ञा भवति। यथा अत्र ददाति इति पदम्, अत्र डुदाय दाने इति धातुः वर्तते। अत्र द्वित्वं दा इत्यस्य भवति। तत्र द्वित्वे सति यतो हि अत्रापि तिप् प्रत्ययः लटि तिपि दाति इत्यवस्थायां शपि शपः श्लौ सति अत्र द्वित्वे सति दादा इति भवति। अभ्यापूर्वम् अभ्यास संज्ञा, अभ्यास ह्रस्वः ददाति इति भवति। अत्र उभे अभ्यस्तम् इति सूत्रेण एतस्य अभ्यस्त संज्ञा भवति। यदा अभ्यस्त संज्ञा भवति तदा यदा झी प्रत्यय ददा झी इति भवति। अत्र छ इत्यस्य स्थाने अदभ्यस्तात् इति सूत्रेण सिजभ्यस् विदभ्यश्च एवं तत्र अभ्यस्त तत्र अति इति आदेशः भवति। अभ्यस्तात् अति इति आदेशः। अनन्तरम् अश्नाभ्यस्तयोरातः इत्यनेन आकारस्य लोपः, दाघटकस्य आकारस्य लोपः, तेन ददति इति रूपं भवति लटि प्रथमा बहुवचने। एवं शत्रुप्रत्यये ददति इति भवति। तथैव डुधाय धारणपोषणयोति धातुः, तत्रापि लोट लकारे प्रथम पुरुषे बहुवचने दधतु इति रूपं भवति। तो एवं अभ्यस्त संज्ञायाः प्रयोजनं कुत्र वर्तते तस्य उदाहरणम् अत्र ददति, ददत्, दधतु इति काशिकाकारेण उपन्यस्तम्। अत्र प्रश्नः भवति, यथा पूर्वमस्माभिः उक्तम् आसीत्, अत्र उभे ग्रहणं किमर्थम्? तदा उच्यते ने निजत इत्यत्र अभ्यस्तानामादिः इति समुदाय उदात्तत्वं यथा स्यात्। एतदर्थं करते। अत्र अभ्यस्तानामादिः अत्र ने निजत इत्यत्र समुदायस्य अर्थात ने घटकस्य एकारस्य नि घटकस्य इकारस्य च तादृश समुदाय उदात्तत्वं भवति। अन्यथा किं स्यात्? प्रत्येकं पर्यायेण स्यात्। तो पर्यायेण न भवतु, समुदाय उदात्तत्वं यथा स्यात्, एतदर्थम् अत्र उभे इति ग्रहणं कृतं वर्तते। एवं उभे इत्यस्य विषये अत्र कथितं वर्तते। अग्रे तावत् उक्तं वर्तते अभ्यस्त प्रदेशाः अभ्यस्तानामादि इत्येवमादयः यत्र अभ्यस्त इति संज्ञायाः तत्र उल्लेखः वर्तते कार्यविधानाय उद्देश्यत्वे। अत्र विषये भाष्यकारः उभे अभ्यस्त इति सूत्र विषये किं वदति किंच विचारे तावत् विचारयामः। भाष्यकारः कथयति, पूर्वं तत्र वार्तिकं वर्तते उभे अभ्यस्तमिति सूत्र विषये अभ्यस्त संज्ञायां सह ग्रहणम्, अभ्यस्त संज्ञायां उभे अभ्यस्तं सह एव रूपेण सूत्रस्य स्वरूपं वक्तव्यम्। प्रश्नः भवति किमर्थम् अत्र तथा उच्यते? अत्र सहग्रहणस्य प्रयोजन विषये अत्र प्रदीपकारः कथयति यत् सहभूतयोः परस्परापेक्षयोः एकाभ्यस्त संज्ञा यथा स्यात्।
सहभूतयोः परस्परापेक्षयोः एकाभ्यस संज्ञा यथा स्यात् इत्येव अर्थमत्र सहग्रहणं करणीयम्, अन्यथा पर्यायेण स्यात्, कदाचित् पूर्वस्य कदाचित् परस्य एवं उच्यते। एतस्य विषये नागेशः किञ्चित् नूतनं ब्रूते। सः कथयति अत्र सहग्रहणं न क्रियते चेत् तर्हि प्रत्येकं वाक्यपरिसमाप्ति न्यायात् अत्र द्वयोः द्वे संज्ञे स्यात्, यथा पूर्वस्माभिः उक्तं पर्यायेण तत्र एकस्य अपरस्य च संज्ञे भवेत्, अतः सहग्रहणं करणीयं। द्वयोः एकैव संज्ञा भवति, एवं नास्ति पूर्वं यत्र पूर्वभागः यः वर्तते तस्यापि अभ्यस्तसंज्ञा, द्वितीयभागः यः वर्तते तस्यापि अभ्यस्तसंज्ञा, एवं नास्ति। प्रश्नः भवति सह पदप्रयोगविषये सहग्रहणं करणीयं, तर्हि दोषः कः स्यात्? उच्यते आद्युदात्तत्वे पृथग् अप्रसंगार्थम्। अत्र सह पदग्रहणस्य प्रयोजनमत्र प्रतिपादयति पूर्वपक्षतया। आद्युदात्तं सहभूतयोर्यथा स्यात् एकैकस्य मा भूत्। अभ्यस्तानामादि इति सूत्रं वर्तते आद्युदात्तविधायकम्। तो यस्मिन्नेव अभ्यस्तकार्ये अदोषः तदेव पठितम्। यस्मिन् एव अभ्यस्तकार्ये अदोषः, यस्मिन् अभ्यस्तकार्ये दोषः नास्ति तदेव पठितम्। किं पठितम्? अनुदात्तं पदमेकवरजम् इति नास्ति यौ पद्येन संवाहः। अतः अत्र एक कालवच्छेदेन उभयोः स्यात्। यदा एकस्य भवति अन्यः अनुदात्तः भवति, उभयोः भौतमेव नार्हति। यस्मिन्नेव अभ्यस्तकार्ये अदोषः तदेव पठितम् अनुदात्तं पदमेकवर्जम् इति नास्ति यौ पद्येन संभवः। यौ पद्येन तथा न भवितुमर्हति। पर्यायस्तर्हि प्रसज्येत। पर्यायतः स्यात्, एकदा प्रथमस्य एकदा द्वितीयस्य पर्यायत्वं स्यात्। उच्यते पर्यायस्तर्हि प्रसज्येत, पर्यायस्य पूर्वस्य तावत् परेण रूपेण व्यवहिता न भविष्यति। पर्यायश्च पूर्वस्य तावत् परेण रूपेण व्यवहिता तत् न भविष्यति। परस्य तर्हि स्यात्, तत्र आचार्यप्रवृत्तिर्ज्ञाप्यति न परस्य भवति यदयं बिभेति इत्यादीनां पीति प्रत्ययात् पूर्वमुदात्तत्वं भवति इति शास्त्रे। एवं व्यवधान न पूर्वस्य ज्ञापकात् न परस्य, उभयोऽपि न स्यात्। अतः उच्यते चेदम् अभ्यस्तानाम् आदि उदात्तो भवति तत्र स एव दोषः पर्यायः प्रसज्येत। अभ्यस्तानाम् आदि तत्र स एव दोषः, पूर्वं दोषः दत्ता वर्तते, स एव दोषः अत्रापि आपतेत। अतः अत्र सहग्रहणं करणीयम्। एवं रूपेण सहग्रहणविषये वार्तिककारः द्वाभ्यां वार्तिकाभ्यां सहग्रहणस्य तर्कमत्र प्रस्तुतवान्। तत्र तस्मिन् प्रश्ने विचारयन् भाष्यकारः कथयति सहग्रहणं न कर्तव्यम्। सहग्रहणस्य आवश्यकता एव नास्ति। तर्हि कथं तत्र यत्र ये दोषाः दत्ताः सन्ति तेषां दोषाणां निराकरणं कथं भवितुमर्हेत् इति विषये अत्र कथयति भाष्यकारः। न कर्तव्यम्, उभे ग्रहणं क्रियते तत्सहार्धं विज्ञास्यते। उभे ग्रहणं यत् क्रियते तेन तत्र सहार्थमेव विज्ञायते। अस्ति तो एवं अत्र उच्यते अस्ति अन्यत् उभे ग्रहणस्य प्रयोजन। अत्र उभे ग्रहणस्य प्रयोजनं
अन्यतो वर्तते उभे ग्रहणार्थमेव तत्र न वर्तते यद् उभयो ग्रहणं स्यात् किं प्रयोजनं वर्तते उभे ग्रहणं संज्ञ निर्देशार्थम अर्थात उभे इत्यनेन समुदितः समुदायः तत्र उद्देश्यं भवति इति कृत्वा तत्र उभे ग्रहणं चरितार्थं भवति उभे ग्रहणं संज्ञ निर्देशात् तदा उच्यते एवं नास्ति अंतरेण अपि उभे ग्रहणं प्रक्लिप्तः संज्ञ निर्देशः अर्थात उभे ग्रहणं विनापि उभे ग्रहणं अंतरेणापि इति अंतरेणाम अर्थात विनापि संज्ञा निर्देश प्रक्लिप्तः संज्ञा निर्देश तत्र स्वीकृतः वर्तते कथं द्वे इति वर्तते द्वे इत्यस्य तत्र अनुवृत्तिर्भवति तदा उच्यते इदं तर्हि प्रयोजनं पुनः प्रयोजनं तत्र दर्शयति इदं तर्हि यत्र उभे शब्द रूपे श्रूयेते तत्र अभ्यस्त संज्ञा यथा स्यात् यत्र उभे शब्द रूपे श्रूयेते तत्र अभ्यस्त संज्ञा स्यात् इह मा भूत ईर्षति इत्सन्ति इप्सन्तीति इत्सन इप्सन ऐत्सन ऐत्सन अत्र न भवति किमर्थं यतो हि अत्र पूर्वपदं सम्यक्तया न श्रूयते उभय शब्दे न श्रूयते इति वक्तव्यम् अद्भावः नुम् प्रतिषेधः जुस् भाव इत्येते विधेयाः प्रसज्येत अद्भावः नुम् प्रतिषेधः जुस् भाव इत्येते विधेयाः तत्र प्राप्ताः स्युः तो किंच स्यात् किं करणीयमत्र तो एवं यदा इत्थं प्रतिपादयति आचार्यः भाष्यकारः तथा उच्यते अदभावः नुम् प्रतिषेधः जुस् भाव इत्येते विधेयाः प्रसज्येत यदा एवम् उच्यते तर्हि अद्भाव तत्र अदभ्यस्तात् इति सूत्रेण अदभावः प्राप्नुयात् एवमेव अत्र नुम् प्रतिषेधः झेर्जुस् इत्येन जुष भावः इत्येते विधेयाः तत्र प्राप्नुयुः उच्यते अत्र अदभावे तावन्न दोषः अदभाव विषये यद् भवतः कथनं वर्तते तत्र दोषः नास्ति कथं सप्तमे योग विभागः करिष्यते इदमस्ति अदभ्यस्तात् सप्तमर्थात् सप्तमाध्याये तत्र योग भावः करिष्यते अदभ्यस्त अतः आत्मनेपदेषु च अद्भवति अग्रे तावत् अत्र विचारः प्रवर्तते यत् सप्तमे योग विभागः करिष्यते इदमस्ति अदभ्यस्तात् इति तत् आत्मपदेषु चाद्भवति अनत इत्युभयो शेषः अदभ्यस्तात् अभ्यस्तात् अत् तत्र आत्मपदेषु यतो हि अदभ्यास अत्र आत्मपदेषु इति अपरः योगः भवति आत्मपदेषु च अत् भवति इति अनत इत्युभयोः शेषः यदप्युच्यते नुम् प्रतिषेधः इति एकादेशे कृते व्यवर्गाभावान् तत्र नुम् न भविष्यति अतः तत्र दोषः न भवति इदमि सम्प्रदार्यं नुम् प्रतिषेधः क्रियताम् एकादेशः किं करणीयमत्र किमत्र कर्तव्यम् भाष्यकारः प्रतिपादयति परत्वान्नुम् प्रतिषेधः तदा उच्यते परत्वान्नुम् प्रतिषेधः भगवान् कथयति किन्तु एकादेशस्तु नित्यः भवति कृतेपि नुम् प्रतिषेधे प्राप्नोति अकृते प्राप्नोति तदा उच्यते एकादेशोऽपि अनित्यः अन्यस्य कृते नुम् प्रतिषेधे प्राप्नोति अन्यस्य अकृते शब्द प्राप्नोति अतः शब्दान्तरस्य प्राप्नुवन् विधि अनित्या तो यदा अनित्या तर्हि अत्र
अत्र नुम् प्रतिषेधः इत्यस्य स्थितिः स्यात्। उच्यते अंतरंगस्तर्हि एकादेश। अत्र एकादेशः अंतरंगः भवति। अंतरंगात् तत्र नित्यमपि बाधते अंतरंगम शास्त्रम्। प्रश्नः भवति यतो केवलम् अंतरंग कथनेन किमपि शास्त्रम् अंतरंगं न भवति। तत्र अंतरंगस्य यत् स्वरूपं तत्स्वरूपं तत्र घटितं भवेत्, तदैव तत्कार्यम् अंतरंगं भवितुमर्हति, अन्यथा न। तो कथं भवान् कथयति अंतरंगात् इति? तदा उच्यते अत्र वर्णौ आश्रित्य एकादेशः। आगे एकादेशः भवति तर्हि पूर्वप्रयोगस्थाने भवति। वर्णौ आश्रित्य एकादेशः भवति। विधि विषये नुम् प्रतिषेधः। विधि विषये अत्र नुमः प्रतिषेधः भवति। विधिश्च नुमः सर्वनामस्थाने प्राक् तु सर्वनामस्थानोत्पत्तेः एकादेशः। विधि निषेधे विषये नुम् प्रतिषेधः। विधिश्च नुमः सर्वनामस्थाने। विधिश्च नुमः सर्वनामस्थाने सब अत्र भवति। तत्र नित्यत्वात् अंतरंगत्वात् एकादेशः भवति। एकादेशे कृते व्यवर्गाभावात् नुम् प्रतिषेधः न भविष्यति। तत्र नुम् भविष्यति। यदप्युच्यते जुस्भावः भवति एकादेशे कृतेपि तत्र व्यवर्गाभावात् न भविष्यति। एकादेशे कृते व्यवर्गाभावात्, अर्थात् एकादेशे कृते तत्र व्यपवर्गाभावात् न भविष्यति। अत्र कारणमेवं वर्तते, अत्र भिन्नता न प्रतीयते। भिन्नता प्रतीयतेरभावात् अत्र न भविष्यति। एकादेशः उच्यते केन चात्र एकादेशः। एकादेशः केन स्यात्? उच्यते अन्तिना। अन्त इति पदेन स्यात्। न अत्र अन्तिभावः प्राप्नोति। अन्तिभावः इत्यत्र न मिलति, प्राप्नोति। उच्यते किं कारणम्? इत्युक्ते जुस्भावेन। तो एवं रूपेण तत्र दत्तमस्ति यत् अत्र वर्णौ आश्रित्य एकादेशः विधि विषये नुम् प्रतिषेधः। विधिश्च नुमः सर्वनामस्थाने परिभवति। प्राक् तु सर्वनामस्थानोत्पत्तेः एकादेशः। अतः तत्र नित्यत्वात् अंतरंगत्वात् च एकादेशः भवति। एकादेशे कृते व्यपवर्गाभावात् अर्थात् पृथक्तया उपलब्ध्यभावात् नुम् प्रतिषेधः न भविष्यति एवं उक्तवान्। यदप्युच्यते जुसभावः इति तस्मिन् विषये भवति। एकादेशे कृते व्यपवर्गाभावात् न भविष्यति, तत्रापि दोषः न भवति। एकादेश इत्युच्यते केन च अत्र एकादेशः उच्यते अन्तिना। अन्तपदेन एकादेशः भवति, न अत्र नातिभावे। न अत्र अन्तिभावः प्राप्नोति। अन्तिभावः न प्राप्नोति। किं कारणम्? जुस्भावेन बाध्यते। जुस्भावेन जेर्जुस् इति जुस्भावेन तद् बाध्यते। किं कारणं? शपाव्यवहितत्वात्। शपाव्यवहितात् तादृशं विधानं भवति। एकादेशः पूर्वविधौ सन्निभात् भवति इति। तो एवं अत्र एते प्रश्नाः अत्र उत्थापिताः, तेषां समाधानं विहितम्। अत्र जुस्भावः न भवति कथं? शपाव्यवहितात् एकादेशे कृते नास्ति व्यवधानम्। एकादेशः पूर्वविधौ स्थानवत् भवति इति व्यवधानमेव। तदा उच्यते किं पुनः कारणं निमित्तवान् अन्तिरेकादेशं तावत् प्रतीक्षते। किं कारणं पुनः निमित्तवान् अन्तिः एकादेशं तावत् प्रतीक्षते? कथं भवति? उच्यते अत्र
एकादेशः पूर्वविधौ स्थानवत् भवति इति व्याख्यानमेव। एकादेशे कृते नास्ति व्यवधानम्। एकादेशः पूर्वविधौ स्थानवत् भवति इति व्यवधानमेव। कश्चन पुनः एवं समादधाति तदा उच्यते किं पुनः कारणनिमित्तवान् अन्तिः एकादेशं तावत् प्रतीक्षते न पुनः वाक्येन निमित्तम् अस्ति इत्यन्ति भावेन। तो एवं अग्रे तावत् उच्यते एकादेशः पूर्वविधौ भवति इति व्यवधानमेव। एकादेशः यः जातः तत्र पूर्वविधौ स्थानस्य तेन दोषात् प्रापतेत। उच्यते किं पुनः कारणं निमित्तवान् अन्तिः एकादेशं तावत् प्रतीक्षते। यस्य निमित्तं वर्तते एवं भूतः निमित्तवान् अन्तिरेकादेशं न प्रतीक्षते न पुनस्तावत्येव निमित्तम् अस्ति अन्तिभावेन भवितव्यम्। तदा उच्यते इहापि तर्हि वा तावत्येव निमित्तम् अस्ति अन्वय अत्र अन्वय भवति। एकादेशे पूर्वविधौ स्थानिवद् भवति इति वक्तव्यम् उच्यते। किन्तु पुनः किं कारणं निमित्तवानन्तिरेकादेशं तावत् प्रतीक्षते। तो एवं एतस्मिन् विषये अत्र चिन्तनं वर्तते। अग्रे तावत् उच्यते इहापि तर्हि तावत्येव निमित्तम् अस्ति इति अन्तिभावः स्यात्। इहापि एतस्मिन् अस्ति लभ्यते तावत्येव निमित्तम् अस्ति। तावत्येव तस्य निमित्तता स्वीक्रियते यत्र अत्यन्तिभावः स्यात्। यत्र अत्यन्तिभावः स्यात् तेन अने निजुः अने पर्यवेशेषु। अग्रे तावत् उच्यते इहापि तर्हि तावत्येव निमित्तम् अस्ति इति अत्यन्तिभावः स्यात् अने निजुः पर्यवेक्षिषुः। अत्र एवं न करणीयम्। एवं अग्रे तावत् उच्यते किं पुनः कारणं निमित्तवान् अन्ति एकादेशं तावत् प्रतीक्षित न पुनस्तावत्येव निमित्तम् अस्ति इत्यनु इत्यन्ति भावेन भवितव्यम्। उच्यते इहापि तर्हि प्राप्नोत्येव। तो एवं अत्रोच्यते किं पुनः कारण निमित्तवान् अन्तिः एकादेशं तावत् प्रतीक्षते न पुनः तावत्येव निमित्तम् अस्ति इति द्रव्यम्। अग्रे तावत् उच्यते अने निजुः पर्यवेविषुः। अत्र अन्तिभावे कृते अग्रे तावत् उच्यते यत् अथवा यद्यपि निमित्तवान् अन्तिः अयं तस्य जुस्भावः अपवादः इति वक्तुं शक्यते। न च वाद विषये उत्सर्गः विविशते। वाद विषये उत्सर्गस्य शास्त्रे प्रवृत्तिः न भवति। अतएव अग्रे कथयति एवं तर्हि तावत्येव निमित्तम् अस्ति इत्यन्ति भावः। तो एवं अत्र भूयान् विचारः वर्तते। अग्रेपि अत्र बहु वक्तव्यं वर्तते किन्तु अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।